राधा राधा श्री राधा श्री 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 राधा वृंदावनेश्वरि तवैव पदारविन्दौ प्रेमामृतैकमकरन्द रसौघपूर्णम् हृद्यर्पितं मधुपते स्मरतापमुग्रं निर्वापयत् परमशीतलमाश्रयामि कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपाल चूड़ामणि फुल्लेन्दीवर कान्तिमिन्दुवदनं बरहावतं सप्रियं श्रीवत्साङ्कमुदार कौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनु गोपसंगाव्रतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे रसघन मोहनमूर्ति विचित्रकेली महोत्सवोल्लसितं राधाचरण विलोडित रुचिरशिखण्डं हरे वन्दे राधाचरण विलोडित शिखण्डं हरिं वन्दे अथ श्री गोपाल सहस्त्रनाम स्तोत्र प्रारंभः। ओम क्लीं देवः कामदेवः कामबीज शिरोमणिः श्री गोपालो महिपालः सर्ववेदांगपारगः धरणीपाल गोधन्यः पुंडरीकः सनातनः गोपतिर्भूपति शास्ता प्रहर्ता विश्वतो मुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसु मत्स्यो भीमः गुरुभर्ता हर्ता वाराह मूर्तिमान् नारायणो ऋषिकेशो गोविंदो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्ष पुंडरीक शुभावः दुर्वासः कपिलो भौमः सिन्धुसागर संगमः गोविंदो गोपतिर्गोत्र कालिंदी प्रेम पूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नंदादि गोकुलत्राता दाता दारिद्र भंजना सर्वमंगलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिंधुजः गजगामी गजोद्धारी
कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दममर्दनः सहस्राक्ष पुरीभेत्ता महामारी विनाशनः शिव शिवतमो भेता बलाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारति श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दावती कुलग्रामे धामे ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामे रामः श्रियपतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधायितो राधे राधा चित्त प्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधावशीकरो राधा हृदयाम्भोज षट्पदः राधालिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृन्दापतिः कोशनिधिः कोकशोक विनाशकः चन्द्रपतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली हेली हरधर प्रियः राधा मुखाब्जमार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणी प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधो मलः नागो नवाम्भो विरदो वीरहा वरदो बली गोपथो विजय विद्वान् शिविविष्टः सनातनः परशुराम वचोग्राही वरग्राही श्रृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जरा व्याधि विघातकः द्वारकावास तत्त्वज्ञो हुतासन वरप्रदः यमुना वेग संहारी नीलांबरधरः प्रभो विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनीभूतो वमनो वमनारोहः यशोदानन्दनः कर्ता यमलार्जुन मुक्तिदः उलूखले महामानी दामबद्ध्या वैशमी भक्तानुकारी भगवान् केशवोचलधारकः केशिहा मधुहा मोहि वृषासुरविघातकः अघासुर विनाशी च पूतना मोक्षदायकः उपजा विनोदि भगवान् कंस मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटि सुशीतलः रविकोटि प्रतीकाशो वायुकोटि महाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलावपुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो
रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषण वरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषण संहारी साकेत पुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधोमरः माधवो मधुहा माध्वी माधविको माधवो मधु मुञ्जाटवी गाहमनो धेनुकारिर्धरात्मजः वंशीवट बिहारी च गोवर्धन वनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्त कथाकारी वृषभानो सुतापतिः राधा प्राणसमो राधा वदनाब्ज मधुव्रतः गोपीरञ्जन देवज्ञो लीला कमल पूजिता क्रीडा कमलसन्दोः गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहा कामः कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो वालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्र द्वारकेन्द्रो मथुरा वल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवढोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यो करो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूसरो भामो भामको भ्रामको हरि सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभु महाधनो महावीरो वनमाला विभूषणः तुलसीदाम सौभाग्यो जालन्धर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहवह्निश्च वाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वराधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामससत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयोऽमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णु सचीपति वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपिकालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी
राधारमण सुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः काम श्याम सुख श्रीधः श्रीपति श्रीनिधिकृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपाले चित्तहर्ता च कर्ता संसार तारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विदुर्दाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वने वनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वरधन्यो वर्धनो वर्धी वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारक जनप्रियः गोपालरमणी भरता साम्बकुष्ठविनाशनः रुक्मणी हरण प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभरता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वश्रेयसं शिवं भद्रं भावुकं भविकं शुभम् शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्यो देवो दीनानाम् उद्धारकर्णक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलाययो गुली गुग्गुली मारकी शाखी वटः पिप्पलकः कृति मलेक्षा कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोद्धीरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भावी भयापः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वित लोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमार्ति यमनो यामी याम विधायकः वंसुली पांसुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो वदराश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवती सुतः अमरारे निहन्ता च सुधा सिन्धुर्विधोदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपति श्रीधः श्रीदेवो देवकी सुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवो देवो
महेश्वरः चक्रपाणि कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररतः शारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसङ्घातः पूतनारिर्नृकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुप्राज्ञो प्रकृत्य स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरु क्षीराब्दिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रह मन्दस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनश्चाणुरान्द्रनिषूदनः इन्दीवरदलश्यामो बरही बरहावतंसकः मुरलीनिधाह्लादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रू युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रह गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणम् सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्यो भीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी
कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्य भामा जाम्बवती प्रियः मित्रवृन्दानाग्नजिति लक्ष्मणा समुपासितः सुधाकरकुले जातो नन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीषु भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथ सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञ सर्वसुलभ सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभाव कैवल्यो दायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञ सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसङ्गः सर्वधर्मपरायणः आपन्नार्ति प्रशमनो द्रौपदी मानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी वाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थसञ्जनसारथी नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्याहतबलैश्वर्य सम्पन्न पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुष्मणा मार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राण साक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञो शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथ श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनाव्रतो नन्तो वृन्दावनसमाश्रयः वेणुवादलतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणिः परज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो
व्यापको लोकपावनः सप्तकोटि महामंत्र शेखरो देवशेखरः विज्ञान ज्ञान संधानस् तेजो राशिर्जगत्पतिः भक्तलोक प्रसन्नात्मा भक्त मंदार विग्रह भक्तदारिद्र्यगमनो भक्तानां प्रीतिदायकः भक्ताधीन मनाः पूज्यो भक्तलोक शिवंकरः भक्ताभीष्टप्रदा सर्व भक्ताघोरनिकृन्तनः अपार करुणा सिंधुर भगवान भक्त तत्परः अपार करुणा सिंधुर् भगवान् भक्ततत्परः अपार करुणा सिंधुर भगवान भक्त तत्परः अपार करुणा सिंधुर् भगवान् भक्ततत्परः जय जय श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्त्रनाम स्तोत्रम की जय जय श्री हरि वंश अथ महात्म्यम इति श्री राधिकानाथ सहस्त्रम नाम कीर्तनम स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं वैष्णवानां प्रियकरम महारोग निवारणम ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणम परद्वेष समन्वितम मानसं वाचिकं कायं यत्पापं पापसंभवं सहस्रनाम पठनात् सर्वं नश्यति तत्क्षणात् दारिद्र्ययुक्तो यो वैष्णवो विष्णुभक्तिमान् कार्तिक्यां सम्पठेद् रात्रौ शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमान् सुगन्धि पुष्पचन्दने पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च राधाध्यानाङ्कितो धीरो वनमाला विभूषितः शतमष्टोत्तरं देवी पठेन्नाम सहस्रकम् तुलसीमालया युक्तो वैष्णवो भक्तितत्परः रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः यः पठेद्वैष्णवो नित्यं स याति हरिमन्दिरम् कृष्णेनोक्तं राधिकायै मयि प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं मया त्वयि प्रोक्तमेतत् सुदुर्लभम् गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन सठाय पापिने चैव लम्पटाय विशेषतः न दातव्यं न दातव्यं न दातव्यं कदाचन देयं शिष्याय शान्ताय विष्णुभक्तिरताय च गोदान ब्रह्म यज्ञा देर्वाजपेय शक्तस्य च अश्वमेधसहस्रस्य फलं पाठे भवेत् ध्रुवम् एकादश्यां नरः स्नात्वा सुगन्धिर्द्रव्यतैलकैः आहारं ब्राह्मणे दत्त्वा दक्षिणां सर्वभूषणम् तत् आरम्भकर्तास्मात् सर्वं प्राप्नोति मानवः सदावृतं सहस्रं च यः पठेत् वैष्णवो जनः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात् यद्गृहे पुस्तकं देवी
पूजितं चैव तिष्ठति न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्वादिभूतयक्षाद्या नश्यन्ति नात्र संशयः श्रीगोपालो महादेवी वसेत् तस्य गृहे सदा गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितं जय जय श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रस्य महात्म्यम की जय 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 श्री हरि वंश